देवतायामाथाय ब्रह्मवर्चसी भवति मुखम्बा एतन्नक्षत्राणां यः कृत्तिकाः स्वद्यमाधत्ते मुख्यये भवति अथो खलु अग्निनक्षत्रमित्यपजायन्ति ग्रहाणहदाहुतो भवति प्रजापतियो हिन्यामग्निमसृता तन्देवारोहिण्यामागतत ततो वैते सर्वान् रोहानरोहन् तद्रोहिण्येरोहिणित्वं यो रोहिण्यामग्निमाधत्ते पृथ्नोत्येव सर्वान् रोहान् रोहति देवा वै भद्राः सन्तोऽग्निमातित्सन्ता तेषामनाहितोऽग्निरासीत् अथैभ्यो वामम्बस्वभाक्रामदे ते पुनर्वस्वोरानदत ततो वै आनवामम्बसोपावर्तत यः पुरा भद्रः सन्पापीयान् स्यात् स पुनर्वस्वोरग्निमादधीत पुनरेवैनं वामम्बसोपावर्तते भद्रो भवति यः कामये तथा न कामामे प्रजास्विनी पादेभ्यो वसन्तहि संवत्सरभेदत्वदञ्जलेत् द्वौवासौ नियमस्समासेन तस्मिन् नियमविशेषाः त्रिषाणमुदपरमस्परिः चतुर्थकालमानभक्तः स्यात् अहरहर्वापैक्षमश्नीयात् औगम्बरेभिः समिद्भिरग्निं परिजरेत् पुनर्माभैत्विन्द्रियविद्येते नानुवाकेन उद्धतपरिभूताभिरद्भिः कार्यं कुर्वीत असञ्चयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये छन्दमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेति प्रतहोमाः प्रवर्ग्यवतादेशः अरुणाकान्नर्ययः अरण्ये धीरन्